श्री आंजनेय द्वादशनाम स्तोत्रम्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः, रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः, उदधीकर्मणश्चैव सीताशोकविनाशकः, लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः, द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः, स्ववापकाले पठे नित्यं यात्राकाले विशेषतः, तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्।
हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुणसखः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः
रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत् हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः
उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः
लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः
द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः द्वादशैतानि नामानि कपीन्द्रियस्य महात्मनः
स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। हनुमानञ्जनासूनुः वायुपुत्रो महाबलः रामेष्टः फलगुणसकः पिङ्गाक्षो मितविक्रमः उदधीकर्मणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः 12 नामानि कपीन्द्रियस्य महात्मनः स्ववापकाले पठे नित्यं यात्राकाले विशेषतः तस्य मृत्युभयं नास्ति सर्वत्र विजयी भवेत्। इति श्री आञ्जनेय 12 नाम स्तोत्रम् श्री हनुमतार्पणमस्तु। ओम हनुमते नमः।